विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतिजगविभूषिताय गौरी सुताय गणनाथ नमो नमस्ते। भक्तातिनाशपराय गणेश्वराय सर्वेश्वरं यशुभुदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्ता प्रसन्नवरदाय नमो नमस्ते। या श्रीसंसुतीनां भवनेशलक्ष्मीः पापात्मनं कृतधियं हृदये सुबुधि शरदं शतमकुलजन प्रभसलजं तातमनतः सं परिपलाय देवीशम्। ओम भूर्भुवस्वः श्रीलक्ष्मीनारायण देवताः ध्यानं नमस्कारं समर्पयामि। नमस्कारं समर्पयामि। ओम शान्ताकारं भुजङ्गशयनं पद्मनाभं मसूरीश्वरं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम लक्ष्मीकान्तं कमलनयनं योगिध्यानगम्यं वन्दे विष्णुभवभयहरणं सर्वलोकैकनाथं नः सर्वलोकैकनाथं नः सर्वलोकैकनाथं नः।